शुक्लां वृधरं कृष्णं शशिवर्णं चतुर्दशं ध्याये सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीतिकूलचौराय तस्मै कृष्णाय नमः। संसारमहीरुहस्य बीजाय चूडामणी कृतविधुर्वलयी कृतवास्भिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। ज्ञानं यन्निर्विकल्पाख्यं तदतीन्द्रियमिष्यते। चक्षुःसंयोगाद्यनन्तरं घटः इत्याकारकं घटत्वादिविशिष्टं ज्ञानं न सम्भवति। पूर्वं विशेषणस्य घटत्वादेर्ज्ञानाभावात्। तर्हि इदानीं ज्ञानस्य द्वैविध्यमस्ति, निर्विकल्पकं ज्ञानं सविकल्पकं ज्ञानम् इति। तत्र निर्विकल्पकज्ञानस्य निरूपणम् आरभ्यते। तत्र घटः इति अयं घटः इति वा घटः इति ज्ञानं यद्भवति, घटस्य चक्षुःसंयोगवशात् यत् ज्ञानं जायते तत्र कथं भवति? घटत्वं घटः घटघटत्वयोर्मध्ये विद्यमानसम्बन्धः, स एव संसर्गः इत्यप्युच्यते। तद्विषया तद् एतत्त्रय अवगाहि ज्ञानं भवति, तस्यैव अभिलापः घटः इति भवति। किन्तु एतादृशं ज्ञानं साक्षात् नैव सम्भवति, यतः इदं विशिष्टज्ञानं, यतः घटः घटत्वविशिष्टः भवति, अतः इदं विशिष्टज्ञानं, विशिष्टज्ञानं प्रति विशेषणज्ञानं कारणम् इति कार्यकारणभावः। तर्हि विशिष्टबुद्धौ विशेषणज्ञानस्य कारणत्वात्, अतः एतादृशं चक्षुःसंयोगाद्यनन्तरं घट इत्याकारकं ज्ञानं न सम्भवति। अतः तथा च प्रथमतः घटघटत्वयोः वैशिष्ट्य अनवगाह्येव ज्ञानं जायते। वैशिष्ट्यमित्यस्य संसर्गः, तर्हि संसर्गानवगा संसर्गताख्यविषयतानवगाहि ज्ञानं, विषयत्व अनिरूपकं ज्ञानं किञ्चित् जायते इति वक्तव्यं। तत्र केवलं घटत्वं विषयः भवति, न प्रकारः नापि विशेष्यम् इति उच्यते। तथा च प्रथमतः घटघटत्वयोः वैशिष्ट्य अनवगाह्येव ज्ञानं जायते, तदेव निर्विकल्पकम्, तस्यैव निर्विकल्पकमिति संज्ञा। तस्य निर्विकल्पकज्ञानस्य तावत् अभिलापः अथवा प्रत्यक्षं वा न भवति। प्रत्यक्षमित्यस्य अभिप्रायः कः? कदा ज्ञानस्य प्रत्यक्षं भवति इत्युक्तौ अनुव्यवसाये। घटमहं जानामि इति ज्ञानेन घटविषयकज्ञानस्य प्रत्यक्षं भवति। तद्वत् सविकल्पकज्ञानस्य इव निर्विकल्पकज्ञानस्य प्रत्यक्षत्वं न भवति। प्रत्यक्षं तद् तस्य प्रत्यक्षं वा न भवति, तच्च न प्रत्यक्षम्। अतः अतीन्द्रियं निर्विकल्पकं ज्ञानं, तथा हि वैशिष्ट्य अनवगाहि ज्ञानस्य प्रत्यक्षं न सम्भवति घटमहं जानामि इति प्रत्ययात्। घटमहं जानामि इत्यत्र घटत्वघटविषयकज्ञान ज्ञानाश्रयः अहमिति आत्मविशेष्यकघटत्वप्रकारकज्ञानं तत्र विषयः इति वक्तव्यं। तत्र आत्मनि ज्ञानं प्रकारीभूय भासते ज्ञाने घटः, तत्र घटत्वं। तर्हि कथमस्ति? घटमहं जानामि इत्यत्र मुख्यविशेष्यहं भवति आत्मा, तत्र घटविषयकं ज्ञानं प्रकारः, तादृशज्ञाने घटः प्रकारः, घटे च पुनः घटत्वं प्रकारः, यः प्रकारः स एव विशेषणमित्युच्यते। अनन्तरं विशेषणज्ञाने यद्विशेषणं तद्विशेषणतावच्छेदकं, विशेषणे यद्विशेषणं तत् किं भवति? तत् विशेषणतावच्छेदकम् इति उच्यते। विशेषणतावच्छेदकप्रकारकं ज्ञानं विशिष्टवैशिष्ट्यावगाहि ज्ञाने कारणम्। विशेषणतावच्छेदकप्रकारकं ज्ञानम् अपेक्षते, तदेव च विशिष्टवैशिष्ट्यावगाहि ज्ञाने कारणं भवति। निर्विकल्पके च घटत्वादिकं न प्रकारः, घटत्वादिकं निर्विकल्पकज्ञाने न प्रकारः, अपि तु निर्विकल्पकज्ञाने तुरीया विषयता इति काचित् प्रकारता संसर्गता विशेष्यतापेक्षया अतिरिक्ता काचित् विषयता अङ्गीक्रियते, अतिरिक्ता काचित् विषयता अङ्गीक्रियते। घटत्वादिकं तावत् न तत्र प्रकारः, तेन घटत्वादिविशिष्टघटवैशिष्ट्यभानं ज्ञाने न सम्भवति। कुत्र? निर्विकल्पकज्ञाने घटत्वादिविशिष्टघटवैशिष्ट्यभानं नाम घटवैशिष्ट्यस्य घटयोर्मध्ये यद् वैशिष्ट्यं तस्य अवगाहनं न सम्भवति, तस्य विषयता सांसर्गिकी विषयता न सम्भवति इत्यर्थः। घटत्वाद्यप्रकारकञ्च घटादिविशिष्टज्ञानं न सम्भवति, पुनः घटत्वाद्यप्रकारकं घटस्य विशिष्टस्य ज्ञानं न सम्भवति। किमर्थं?
जात्यखण्डोपाध्यतिरिक्तपदार्थज्ञानस्य किञ्चित् धर्मप्रकारकत्वनियमात् जातिज्ञानम् अखण्डोपाधिज्ञानमेव किञ्चिदप्रकारकम् भवितुमर्हति यथा घटत्वम् जातिः घटत्वस्य ज्ञानं स्वरूपतः अपि भवितुम् अर्हति इत्युच्यते। स्वरूपतः घटत्वस्य ज्ञानम् इत्यत्र अभिप्रायः कः इत्युक्तौ घटत्वे पुनः अन्यः धर्मः तत्र प्रकारतया न भाति, किन्तु घटं स्वीकुर्मश्चेत् घटः नापि जातिः नाप्यखण्डोपाधिः, अतः जात्यतिरिक्तः अखण्डोपाध्यतिरिक्तः, अतः घटविषयकं यत् ज्ञानं भवति तदवश्यं किञ्चित् धर्मप्रकारकमेव भवेत्। तर्हि घटः यदि विशेष्यतया भाति तरः तत्र घटत्वं तत्र प्रकारतया भासेत, नाम घटत्वेन रूपेण घटस्य ज्ञानं भवितुमर्हति, न तु स्वरूपतः घटस्य ज्ञानम् इति इत्यतः तत्र जात्यखण्डोपाधि। अखण्डोपाधिः नाम किम् इत्युक्तौ यस्य निर्वचनं न सम्भवति, यस्य अभिनयेन अभिव्यक्तिर्वा न सम्भवति, तस्य विषयस्य अखण्डोपाधिः इति संज्ञा। नाम यस्य निर्वचनम्, इदानीं घटत्वं नाम किम् इति अथवा घटः नाम कः इति स्वीकुर्मश्चेत् तत्र तस्य निर्वचनं सम्भवति कम्बुग्रीवादिमा। निर्वचनं नाम लक्षणं, यस्य लक्षणेन ज्ञानं न सम्भवति, यस्य निर्वचनं न सम्भवति तत् अखण्डोपाधिः इति उच्यते। तर्हि अखण्डोपाधिः पदार्थः यः भवति तस्य स्वरूपतः भानं भवितुम् अर्हति, न तु तदतिरिक्तस्य इत्यतः घटत्वस्य यत् निर्विकल्पकं ज्ञानं तत्र अन्यत् किमपि न प्रकारीभूय भासते, नापि तत्र वैशिष्ट्यम् अवगाहते इत्यतः तस्य ज्ञानस्य प्रत्यक्षमपि न सम्भवति, तदेव च निर्विकल्पकं ज्ञानम् इत्यपि उच्यते इति। इदं निर्विकल्पकस्य निरूपणं। तदुत्तरं महत्त्वं षड्विधेः तुरिन्द्रियं करणं मतं विषयेन्द्रियसम्बन्धो व्यापारस्तु षड्विधः द्रव्यग्रहस्तु संयोगात् संयुक्तसमवायतः द्रव्येषु समवेतानां तथा तत् समवायतः तत्रापि समवेतानां शब्दस्य समवायतः तद्वृत्तीनां समवेतसमवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत्। विशेषणतया तद्वदभावानां ग्रहो भवेत् यदि स्यादुपलभ्येतेत्येवं यत्र प्रसज्यते। तर्हि महत्त्वं षड्विधे हेतुः, षड्विधप्रत्यक्षे महत्त्वं हेतुर्भवति। कथम् इति चेत् तत्पूर्वमुक्तं त्रिणुकादि पदार्थानामेव द्रव्याणामेव कुतः तत्र प्रत्यक्षम् इत्युक्तौ तत्रैव महत्त्वम् अस्ति इत्यतः। गणुकस्य कुतो न प्रत्यक्षम् इत्युक्तौ तत्र महत्त्वस्य अभावात्, तदेव उच्यते द्रव्यप्रत्यक्षे महत्त्वं समवायसम्बन्धेन कारणम्। नाम घटस्य द्रव्यस्य प्रत्यक्षे चाक्षुषप्रत्यक्षे तत्र समवायसम्बन्धेन महत्त्वम् अपेक्षते। द्रव्यसमवेतानां गुणकर्मसामान्यानां प्रत्यक्षे स्वाश्रयसमवायसम्बन्धेन महत्त्वम् कारणम्। द्रव्यसमवेतसमवेतानां गुणत्वकर्मत्वादीनां प्रत्यक्षे स्वाश्रयसमवेतसमवायसम्बन्धेन महत्त्वम् कारणम् इत्यर्थः। महत्त्वं षड्विधे हेतुः, षड्विधेऽपि प्रत्यक्षे महत्त्वं तत्र हेतुर्भवति, कारणं भवति। इन्द्रियं करणं मतम् अत्रापि षड्विधे इति अनुसज्यते, षड्विधे इन्द्रियं करणं मतं, षड्विधे प्रत्यक्षे इन्द्रियं करणम्। तर्हि इन्द्रियत्वं नाम किम्? यतः इन्द्रियमित्यागतम् अतः तत्र जिज्ञासा इन्द्रियत्वं प्रसङ्गात् इन्द्रियत्वं नाम किम् इति आगतम्। इन्द्रियत्वं किं जातिर्वा इत्युक्तौ इन्द्रियत्वं तु न जातिः, पृथिवीत्वादिना साङ्कर्यात्। साङ्कर्यं नाम किम् इत्युक्तौ तत्र पूर्वमेव आगतम्, परस्पर समानाधिकरणयो किम् अभाव, परस्पर अभाव अत्यन्ताभावसमानाधिकरणयोर्धर्मयोः एकत्र समावेशः। तर्हि इन्द्रियत्वविषये कथमस्ति इत्युक्तौ पृथिवीत्वादिना साङ्कर्यात्, यत् जलीयमिन्द्रियं रासनादिकं रसनादिकं तत्र तावत् इन्द्रियत्वमस्ति, पृथिवीत्वं नास्ति। यत्र तु पृथिवीत्वमस्ति घटादौ तत्र इन्द्रियत्वं नास्ति, तयोर्द्वयोः इन्द्रियत्वपृथिवीत्वयोः पार्थिवेन्द्रिये घ्राणेन्द्रिये सत्त्वात् तत्र साङ्कर्यरूपदोषवशात् इन्द्रियत्वं तावत् न जातिः। तर्हि किं नामेन्द्रियत्वं? तर्हि तस्य निर्वचनं वक्तव्यं खलु। इदानीं जातिर्नास्ति चेत् सः सखण्डोपाधिः धर्मः, सखण्डोपाधेः निर्वचनम् अपेक्षते। तर्हि इन्द्रियत्वं नाम किम् इति चेत् शब्देतरोद्भूतविशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम्। इदं दीपिकायामप्यागतम्। शब्देतरोद्भूत
विशेषगुण अनाश्रयत्वे सति ज्ञानकारण मनस्संयोग आश्रयत्वं। तर्हि इदानीं पुनः तत्र तत्र इन्द्रियेषु समन्वयः स्फुटः एव, तत्र सार्थक्यमुच्यते आत्मादिवारणाय सत्यन्तं ज्ञानकारणमनस्संयोगाश्रयत्वं। ज्ञानकारणमनस्संयोगाश्रयत्वं नाम ज्ञानकारणीभूतः यः मनस्संयोगः आत्ममनस्संयोगः तदाश्रयत्वम्। आत्मन्यपि स्यात् मनसीव आत्मन्यपि अस्ति इत्यतः तत्र आत्मन्यतिव्याप्तिः तद्वारणाय शब्देतरोद्भूतविशेषगुण अनाश्रयत्वं। तर्हि आत्मनि शब्देतरोद्भूताः ये विशेषगुणाः ज्ञानादयः ते सन्ति इत्यतः तत्र तादृशविशेषगुण अनाश्रयत्वं नास्ति इति कृत्वा नातिव्याप्तिः। अनन्तरम् उद्भूतविशेषगुणस्य शब्दस्य श्रोत्रे सत्त्वात् शब्देति शब्देतरत्वस्य अनुपादाने उद्भूतविशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्येतावन्मात्रोक्तौ। उद्भूतविशेषगुणः शब्दः, तादृशविशेषगुण आश्रयत्वमेव तत्र श्रोत्रेन्द्रिये विद्यते इति श्रोत्रेन्द्रिये अव्याप्ति स्यात्, अतः तत्र विशेषगुणे शब्देतरत्वस्य निवेशनम्। तथा च शब्देतर उद्भूताः ये विशेषगुणाः ते तत्र न सन्ति। एकं विशेषगुणस्य रूपादेः चक्षुरादावपि सत्त्वात् उद्भूतेति, यदि उद्भूतत्वं यदि न निवेश्यते तर्हि शब्देतरविशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्युच्यते चेत् चक्षुरादौ अव्याप्तिः, यतः तत्र शब्देतरविशेषगुणाः रूपादयः सन्ति इत्यतः तत्र अव्याप्ति स्यात्, अतः उद्भूतत्वं। तत्र तु अनुद्भूतविशेषगुणाः एव विद्यन्ते इन्द्रियादिषु, न तु उद्भूतविशेषगुणाः इत्यतः तत्र अव्याप्तिर्वार्यते। उद्भूतत्वं तर्हि किम्? इदानीम् इन्द्रियत्वं नाम किम् इत्युक्तौ तस्य निर्वचनम् उक्तं, तर्हि इदानीम् उद्भूतत्वम् आगतं, तर्हि उद्भूतत्वमपि किं जातिर्वा न वा इति विचार्यते। उद्भूतत्वं तावत् न जातिः शुक्लत्वादिना साङ्कर्यात्, पुनः अत्रापि साङ्कर्यदोषः, शुक्लत्वादिना साङ्कर्यात्, यतः उद्भूतत्वं तावत् उद्भूतरूपे विद्यते अथवा उद्भूतनीले, तत्र शुक्लत्वं नास्ति। एवं यत्र शुक्लत्वम् अस्ति अनुद्भूतशुक्ले तत्र उद्भूतत्वं नास्ति इत्यतः द्वयोः उद्भूतत्वशुक्लत्वयोः उद्भूतशुक्ले सत्त्वात् तत्र साङ्कर्यरूपदोषवशात् तत्र उद्भूतत्वं तावत् न जातिर्भवति। तर्हि किं नामोद्भूतत्वम् इति चेत् तर्हि तत्र एकः तत्र पूर्वपक्षः यथा न च शुक्लत्वादिव्याप्यं नाना एवोद्भूतत्वमिति वाच्यं। तर्हि उद्भूतत्वं तावत् जातिरिति मास्तु, तत्तच्छुक्ले विद्यमानम् उद्भूतशुक्ले विद्यमानम् उद्भूतत्वं भिन्नमेव भवतु, नाना एव उद्भूतत्वं, तस्य जातित्वं मास्तु। तथा चेत् तत् किं जातं? तद्व्यक्तित्वे पर्यवृतं। तर्हि तच्छुक्लत्वे तदुद्भूतशुक्ले विद्यमानम् उद्भूतत्वं भिन्नम्, एतदुद्भूतशुक्ले विद्यमानम् उद्भूतत्वं भिन्नम् इति नाना एव उद्भूतत्वं भवतु, तस्य किमर्थम् एकत्रीकरणम् अपेक्षते? नाम तत्र अनुगमकं किमपि तत्र अपेक्षते वा इत्युक्तौ, यदि उद्भूतत्वं नाना स्यात् तर्हि उद्भूतरूपेण तत्र उद्भूतरूपस्य चाक्षुषप्रत्यक्षे कारणत्वम् उच्यते। चाक्षुषप्रत्यक्षं कस्य भवति इत्युक्तौ, यस्मिन् द्रव्ये उद्भूतरूपं विद्यते, तर्हि उद्भूतरूपस्य उद्भूतरूपत्वेन रूपेण तत्र द्रव्यचाक्षुषसामान्ये तस्य कारणत्वम् उच्यते। तर्हि इदानीं यदि उद्भूतत्वम् अनुगतः अनुगतरूपेण एकं नैव स्यात् तर्हि नाना एव स्याद् यद्युद्भूतत्वं, तर्हि उद्भूतरूपत्वेन रूपेण तत्र कारणत्वं वक्तुं नैव शक्यते। उद्भूतरूपत्वादिना चाक्षुषादौ जनकत्व अनुपपत्तेः उद्भूतरूपत्वादिना, रूपत्वेन तत्र अनुगतकार्यकारणभावः तत्र, यतः उद्भूतरूपत्वं नाम किम्? उद्भूतत्वविशिष्टं रूपत्वं, तर्हि उद्भूतरूपत्वम् एकं नैव भवितुमर्हति उद्भूतत्वस्य नानात्वे इत्यतः चाक्षुषे तस्य कारणत्वं नैव स्यात् उद्भूतरूपस्य इत्यतः उद्भूतत्वम् अनुगतं किञ्चित् वक्तव्यम्। तर्हि जातिर्नास्ति नानापि नास्ति, तर्हि किम् इति चेत् किन्तु शुक्लत्वादिव्याप्यं नाना एव अनुद्भूतत्वम्, अनुद्भूतत्वं नाना इति स्वीक्रियते। तत्तदनुद्भूतशुक्लेषु विद्यमानानि अनुद्भूतत्वानि नाना, तेषाम् अभावकूटः एव उद्भूतत्वम्। इदानीम् अभावकूटः इति एकः अनुगतः तत्र समुदायरूपः नाम उद्भूतत्वम् इति लब्धम् इत्यतः तेन उद्भूतरूपत्वेन रूपेण चाक्षुषप्रत्यक्षे तस्य कारणत्वम् उद्भूतरूपस्य वक्तुं शक्यते। एवमेव निर्वचनमपि अस्य इदानीम् उपपन्नं, जातित्वा अभावेपि निर्वचनं तु अस्य उपपन्नं यत् अनुद्भूतत्व नाना अनुद्भूतत्वाभावकूटः एव उद्भूतत्वम्। इदञ्चोद्भूतत्वं संयोगादौ अप्यस्ति,
इदानीम् उद्भूतत्वं नाम किम् इत्युक्तौ अनुद्भूत अभावकूटः। तर्हि इदं संयोगेऽप्यस्ति इत्यत एव इन्द्रियलक्षणे विशेषशब्दस्य सार्थक्यम् अथवा विशेषत्वस्य गुणे विशेषत्वस्य सार्थक्यं। नाम यदि गुणे विशेषत्वस्य अनुपादाने इन्द्रियलक्षणं किं भवति, शब्देतर उद्भूत गुणानाश्रयत्वे सति ज्ञानकारण मनस्संयोगाश्रयत्वम् इति। तर्हि इदानीं शब्देतर उद्भूतः गुणः इत्यनेन संयोगादिर्गुणः, तादृश गुण अनाश्रयत्वे सति ज्ञानकारण मनस्संयोगाश्रयत्वम् इत्युक्तौ असम्भवरूपदोष स्यात्। तथा च शब्देतरोद्भूतगुणः संयोगादिः तच्च चाक्षुरादावप्यस्ति, चक्षुरादवप्यस्ति, तेन असम्भवः एव स्यात्। शब्देतर उद्भूतगुण अनाश्रयत्वं कुत्रापि नास्ति इन्द्रियेषु इत्यतः असम्भवरूपदोष स्यात्। अतः प्रकृते विशेषत्वस्य सार्थक्यम्। इदानीं गुणे उद्भूतत्वम् अस्ति वा न वा इत्युक्तौ अस्ति। उद्भूतत्वं किं रूपम्? अनुद्भूत अभावकूटः एव उद्भूतत्वं, तच्च संयोगे अप्यस्ति। अतः शब्देतरोद्भूतगुणः संयोगादिः तादृशसंयोग अनाश्रयत्वं चक्षुरादौ नास्ति इत्यसम्भवः, तद्वारणाय विशेषत्वम् इति विशेषत्वस्य प्रकृते सार्थक्यं सम्भवति। विशेषसंयोगश्च न विशेषगुणः इति कृत्वा नापत्तिः इति। अनन्तरं विशेष्यदलं ज्ञानकारणमनस्संयोगाश्रयत्वस्य अनुपादाने कालादौ अतिव्याप्तिः, शब्देतर उद्भूत विशेषगुण, तत्र विशेषगुणसामान्यमेव नास्ति काले, तर्हि तत्र शब्देतरोद्भूत विशेषगुणानाश्रयत्वं सुतरां सम्भवति। विशेषगुणानाश्रयत्वसत्त्वे नाम विशेषगुण आश्रयत्व सामान्याभावसत्त्वे विशेषाभावः यः शब्देतरोद्भूत विशेषगुण आश्रयत्वाभावः सोऽपि सम्भवति इत्यतः तत्र अतिव्याप्ति स्यात्। तद्वारणाय ज्ञानकारणमनस्संयोगाश्रयत्वं काले ज्ञानकारणमनस्संयोगाश्रयत्वं नास्ति इत्यतः नातिव्याप्तिः। इन्द्रियावयवी अवयवविषयसंयोगस्यापि प्राचाम्मते प्रत्यक्षजनकत्वात् इन्द्रिय अवयववारणाय नवीनमते कालादौ रूपाभावप्रत्यक्षे सन्निकर्षघटकतया कारणीभूतचक्षुःसंयोगाश्रयस्य कालादेर्वारणाय मनःपदम्। ज्ञानकारणसंयोगाश्रयत्वम् इत्येव वक्तुं शक्यते खलु। किमर्थं? ज्ञानकारणमनस्संयोगाश्रयत्वम् इत्युक्तौ प्राचीनानां मते इन्द्रिय अवयवस्यापि इन्द्रियावयवसंयोगस्यापि इन्द्रिय विषयसंयोगस्य इव इन्द्रिय अवयवविषयसंयोगस्यापि कारणत्वम् इति प्राचीनानां मतम्। तर्हि तत्र ज्ञानकारणसंयोगाश्रयत्वम् इन्द्रिय अवयवेऽप्यस्ति इत्यतः इन्द्रियलक्षणस्य इन्द्रिय अवयवे अतिव्याप्तिः स्यात्, तद्वारणाय मनःपदम् निवेश्यते इति। अनन्तरं नवीनानां मते कालादौ रूपाभावप्रत्यक्षे सन्निकर्षघटकतया कारणीभूतचक्षुःसंयोगाश्रयस्य नाम काले रूपं नास्ति इति, काले कालधर्मिक रूपाभावप्रत्यक्षे तत्र रूपाभावप्रत्यक्षे चक्षुःसंयोगः तत्र चक्षुःसंयुक्तविशेषणता इति तत्र कारणं भवति। चक्षुःसंयुक्तविशेषणता काले रूपं नास्ति इति कालधर्मिकरूपाभावप्रत्यक्षे तत् कारणं भवति। तर्हि तत्र सन्निकर्षघटकतया चक्षुःसंयोगः यः अस्ति सः तादृश कालधर्मिकरूपाभावप्रत्यक्षकारणं। तर्हि ज्ञानकारणसंयोगः यः इन्द्रियकालसंयोगः तदाश्रयत्वं काले अस्ति इत्यतः काले तत्र अतिव्याप्तिः इत्यतः तद्वारणाय मनःपदम्। ज्ञानकारणमनस्संयोगाश्रयत्वं काले वा न सम्भवति, इन्द्रिय अवयवे वा न सम्भवति इत्यतः तत्र अतिव्याप्तिर्वाद्यते इति उच्यते। ज्ञानकारणमित्यपि तद्वारणाय तदेव, ज्ञानकारणमित्यपि तद्वारणाय तद् इन्द्रियं करणम् इत्युक्तं। करणं नाम किम्? असाधारणं कारणं करणम् इति। असाधारणत्वञ्च व्यापारवत्त्वं, तर्हि व्यापारवत्त्वे सति असाधारणकारणत्वं करणत्वं तदिन्द्रियस्य अस्ति। तथा च इन्द्रिय किं तत्र प्रत्यक्षे व्यापारः कः इत्युक्तौ इन्द्रियमनस्संयोगः व्यापारः, तत्र तज्जन्यत्वे सति तज्जन्यजनकत्वम् इति कारणत्वं व्यापारत्वम् इन्द्रियमनस्संयोगस्य अस्ति। तादृश इन्द्रियमनस्संयोगरूपव्यापारवत् इन्द्रियं, तच्च असाधारणं कारणम् इत्यतः प्रत्यक्षं प्रति तत् करणं भवति इति उच्यते। तर्हि अत्रैव स्थापयामः। अग्रे व्यापारः नाम सन्निकर्षादीनाम् अस्ति, तद् अग्रिमपाठे भवति।